ॐ श्रीमात्रे नमः कनकदारस्तोत्रम् वन्दे वन्दारु मन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्दुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ती मुङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरतपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमपात्रप्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पले यासामे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षा मानन्दहेतरधिकं मुरविद्विषोऽपि ईषन्निषीदतु मयि क्षणमीक्षणाधमिन्दीवरोदरसहोदरमिन्दिरायः अमिलिताक्षमधिगम्य मुदा मुकुन्दमानन्दकन्दमनि मेषमङ्गमनङ्गतन्त्रम् अकेकरस्थिरकनिकपद्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनयाः कालाम्बुधालि कालाम्बुधालिलतिरोतसि कैटभारे धाराधरे स्फुरति या तटितं गने वा मास्त्यमस्तधावतां महानीयमूर्तिर्भद्राणि मेदिशतु भार्गवनन्दनायाः बाह्यन्तरे मुरजितः श्रितकौस्तु हा भेया हारावलीव हरिनिलहरिनियलमायि विभाति कामप्रधा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजी मधुमर्दनिमन्मथेन मय्या पतेत्तदिहमनन् मन्दरमीक्षिनर्तां मन्दालसं च मकला मकरालाय कन्यकायाः उद्ययानुपवनो द्रविणाम्बुधारा मस्मिन्न किङ्गिञ्च विङ्गशिशौ विशन्ने दुष्मर्मघर्ममुपनी मपनीयचिराय धूरं नारायणप्रणयनी नयनाम्बुवाहा इष्टाविशिष्टमतयो पिनाराययादयार्दृष्टास्त्रिविष्टपदं सुलभं भजन्ते दृष्टिः प्रहुष्टकमलोध दरदीप्तिरिष्टां पुष्टिं कृशिष्टमम पुष्करविष्टरायाः घीदेवतेति गरुडध्वजसुन्दरीति शाङ्खम्भरीति शशिरेकवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्मै नमस्त्रिभुवनैकगरोस्तरुण्यै श्रुत्यै नमोस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्नमायै शक्यै नमोऽस्तु शतपत्रनिकेतनायै नमोऽस्तु पुरुषोत्तमवल्लभायै ನಮೋಸ್ತು ನಾಲೀಕ ನಿಬನಾಯೈ ನಮೋಸ್ತು ದುಗ್ಧೋದರಿ ಜನ್ಮಭೂಮ್ಯೈ ನಮೋಸ್ತು ಸೋಮಾಮೃತ ಸೋಧರಾಯೈ ನಮೋಸ್ತು ನಾರಾಯಣ ನಮೋಸ್ತು ವಲ್ಲೋಸ್ತ ಹೇಮಾಂಭುಜಪೀಟಿ ನಮೋಸ್ತು ಭೂಮಂಡಲ ನಾಯಿಕಾಯೈ ನಮೋಸ್ತು ದೇವಾದಿ ದಯಾಪರಾಯೈ ನಮೋಸ್ತು ಶಾರದ್ಗಾಯುಧವಲ್ಲಮೋಸ್ತೈ ಭೃಗುನಂದನಾ ನಮೋಸ್ತು ದೇವೈ ನಮೋಸ್ತು ವಿಷ್ಣು ಸ್ಥಿತಾಯೈ नमोस्तु लक्ष्मै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोस्तु कन्नै कमलेक्षनायै नमोस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिविरर्चितायै नमोस्तु नन्दा नन्दात्मजवल्लभायै सम्प्रक्रराणि कलेन्द्रियनन्दनानि साम्राज्यधननि रतानि सरोरुहाक्षी त्वद्वन्दनानि दुरिता हरण्यदत्तानि मामेवे मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपाननाविधिः सेवकस्य सकलार्धसम्पदः सन्तनोचि वचनाङ्घा मानसैस्त्वामुरारिहृदयेश्वरीं भजे सरसिजनयने सरोजहस्ते धवलतरांशुकघन्तमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीदि प्रसीदमाह्यं माह्यं दिग्दन् दिग्दन्तिभिः कनककुम्भमुखावसृष्टः सर्वानि हिनि विमलाचारूर्जुल प्लुताङ्गी पातर्नमामि जगतां जननीमशेषलोकातिनाथा गृहिणीमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गतैरपाङ्गैः अवलोकय मम किञ्चनानां प्रथमं पात्रमकृतिं मम दयाया बिल्वाटनीमद्य लसत्सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्भोरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीम् कमलासनपानिना ललाटे लिखितामक्षरपङ्क्तिमस्य जन्तो परिमार्जयत माता रङ्ग्रीनाथे धनिकद्वारनिवासदुःखदुग्धीम् अम्बोरुहं जन्मगृहं भवत्याः वक्षस्थलं भर्तुगृहं मुरारे कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दं स्तुवन्ति ये स्तुभिरमा त्रिभुवमातरं रमां गुणाधिका गुरुतरभाग्यवाजितो भवन्ति ते बुधवातिशायाः कनकदारस्तवं यञ्चकराचार्यनिर्मितं त्रिसन्ध्यं यपटे नित्यं स कुबेरसमो भवेत् नमस्ते स्तु